द्वादश अध्यायपर्यन्तं वयम् अध्ययनं कृतवन्तः। इदानीं किञ्चित् शाङ्करभाष्यसहितं वयम् अध्ययनं कुर्वन्तः स्मः। त्रयोदशः अध्यायः किञ्चित् भाष्यसहितं वयं पठामः। द्वादशः अध्यायः अपि एवमेव वयं पठितवन्तः। तादृशरीत्या एव एतस्यापि अध्ययनं कुर्मः। प्रथमं श्लोकं पठामः, अनन्तरं तस्य विवरणविषये पश्यामः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। सर्वे मिलित्वा पठामः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। पदच्छेदः। इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते। केवलं तत्रैव पदच्छेदः अस्ति। क्षेत्रम् इति अभिधीयते, क्षेत्रमित्यभिधीयते। एतत् यः वेत्ति, एतद्यो वेत्ति, एतत् यः वेत्ति तं प्राहुः क्षेत्रज्ञः इति तत् विदः, तद्विदः। इदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते एतत् यः वेत्ति तं प्राहुः क्षेत्रज्ञः इति तद्विदः। पदार्थं पश्यामः। इदं शरीरम् इत्युक्ते एतत् शरीरम् इत्यर्थः। एतत् वपुः अस्माकं शरीरं। यत् शरीरम् इदानीं वयं पश्यामः तत् शरीरं। कौन्तेय, हे कुन्तीपुत्र, हे अर्जुन, क्षेत्रम् एतस्य नाम किं? क्षेत्रम् इति अस्ति। कर्मफलनिष्पत्ते, कर्मफलकारणेन वयं प्राप्तवन्तः। वयमेव कर्म कृतवन्तः, तदनुसृतं वयं प्राप्तवन्तः इत्यर्थः। इति अभिधीयते इति कथ्यते। एतस्य नाम क्षेत्रम् इति कथ्यते, एवं वदन्ति। एतत् इदं यः वेत्ति, यः पुरुषः जानाति, तं प्राहुः, तं पुरुषं वदन्ति क्षेत्रज्ञः, क्षेत्रवित् इति वदन्ति। क्षेत्रं क्षेत्रवित् इत्युक्ते क्षेत्रं जानाति इत्यर्थः। इति तद्विदः, इति क्षेत्रक्षेत्रज्ञयोः वेत्तारः। क्षेत्रक्षेत्रज्ञः द्वयोः अवगमनं ये कुर्वन्ति ते एव क्षेत्रम् एकम् एकं क्षेत्रज्ञः इति। अन्वयः। कौन्तेय इदं शरीरं क्षेत्रमिति अभिधीयते एतत् यः वेत्ति तं क्षेत्रज्ञः इति तद्विदः प्राहुः। इदं
कौन्तेय इदं शरीरं क्षेत्रम् इति अभिधीयते एतद् यः वेत्ति तं क्षेत्रज्ञः इति तद्विदः प्राहुः श्री भगवान् उवाच तात्पर्यमपि पश्यामः इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः तात्पर्यं किमस्ति हे अर्जुन एतत् वपुः एतत् शरीरं कर्मफलनिष्पत्तेः आधारत्वात् क्षेत्रम् इति कथ्यते एतस्य शरीरस्य नाम क्षेत्रम् इति अस्ति तस्य कारणं किम् कर्मफल कारणेन एव एतस्य उत्पत्तिः भवति कर्मफलानुभवार्थमेव एतादृशं शरीरं वयं स्वीकृतवन्तः तेन कारणेन एतस्य नाम क्षेत्रम् इति वदति यः पुरुषः इदं वेत्ति कः एतत् अवगच्छति तं पुरुषं क्षेत्रवित् इति वदति एतत् क्षेत्रम् इति कः अवगच्छति सः क्षेत्रवित् इति वदति क्षेत्र क्षेत्रज्ञयोः वेत्तारः एवं वदन्ति द्वयोः अपि अवगमनं केषां भवति ते एव एवं वदन्ति इत्यर्थः किञ्चित् चिन्तनीयाः विषयाः सन्ति वयं शाङ्करभाष्यं पश्यामः तत्र अस्माकं व्यक्तता भवेत् नो चेत् अग्रे तस्य चिन्तनं कुर्मः अत्र आरम्भे एव क्षेत्रक्षेत्रज्ञयोः अवगमनाय भाष्ये भाष्यकारेण स्पष्टतया तद् उक्तमस्ति श्लोकस्य पठनात् पूर्वमेव भाष्यं लिखति सप्तमे अध्याये सूचिते द्वे प्रकृति ईश्वरस्य भाष्यमेव सप्तमे अध्याये गीतायाः सप्तमे अध्याये सूचिते तत्र सूचितमस्ति किं सूचितं द्वे प्रकृति किल प्रकृति द्वयम् ईश्वरस्य त्रिगुणात्मिका अष्टधा भिन्न द्वे प्रकृति अस्ति तस्य पुनः अष्टधा भिन्न तद् अष्टप्रकारेण तस्य पुनः अपि विवरणमस्ति अपरा संसारहेतुत्वात् तत्र द्वे प्रकृति इत्युक्तं किल तत्र अष्टधा अभवत् पुनः तत्र अपरा संसार कारणेन तस्य नाम किमस्ति अपरा परा च अन्य प्रकृति किमस्ति परा जीवभूता क्षेत्रज्ञलक्षणा ईश्वरात्मिका परा किमिति अपरा किमिति वदति तत्र अपरा विद्या परा विद्या इति वदति तादृश ज्ञानं तद् द्विविधम् अस्ति इति तत्रैव उक्तमस्ति याभ्यां प्रकृतिभ्याम् ईश्वरो जगदुत्पत्तिस्थितिलय हेतुत्वं प्रतिपद्यते तत्र क्षेत्र क्षेत्रज्ञलक्षण प्रकृतिद्वय निरूपणद्वारेण तद्वतः ईश्वरस्य तत्त्वनिर्धारणार्थं क्षेत्राध्यायः आरभ्यते तत्र क्षेत्र क्षेत्रज्ञः क्षेत्रम् इत्युक्ते किम् अस्ति इत्युक्ते शरीरम् इत्युक्ते किम् अस्ति क्षेत्रज्ञः क्षेत्रं कः अवगच्छति इत्युक्ते आत्मनः विषये यस्य ज्ञानं भवति सः एव क्षेत्रज्ञः इत्युक्ते सः एव आत्मा सः तादृश विषये स्पष्टतया क्षेत्र क्षेत्रज्ञयोः विषये स्पष्टीकरणाय एतस्य अध्यायस्य आरम्भः भवति इति भाष्ये वदति
अत्र किम् उक्तमस्ति चतुर्थ पंचम श्लोकयोः इत्युक्ते कुत्र सप्तमाध्याये ईश्वरस्य द्विविध प्रकृतिः उक्तः पुनः अपि तत्र अष्टविधेन प्रकृति संसारस्य हेतुः भवति इति उक्तम् तत्र अपरा प्रकृति इति उक्तं प्रथमम् अन्यत् अष्टधा यद् विभक्तम् अस्ति तद् अपरा प्रकृति इति उक्तं तदेव संसारस्य हेतुः इदानीं वयं पश्यामः किल तस्य प्रपञ्चस्य हेतु रूपेण कारणरूपेण अपरा प्रकृतिः तस्य अष्टधा विभक्तं तस्य विषये सर्वं तत्र उक्तं सप्तमाध्याये पुनः अपरा प्रकृति एकम् अन्यत् जीवः अथवा चैतन्यं यदस्ति ईश्वरात्मिका भवति तस्य नाम एव क्षेत्रज्ञः तस्य नाम किमस्ति परा प्रकृति इत्यपि उक्तम् द्वयमपि मेलयित्वा इत्युक्ते अपरा परा च मेलयित्वा ईश्वरः सम्पूर्ण जगतः उत्पत्ति स्थिति लयम् एतदर्थं कारणीभूतः भवति तेन कारणेन अत्र क्षेत्रं क्षेत्रज्ञः इति द्विविध प्रकृतिः यदस्ति तस्य निरूपणम् अत्र भवति तदर्थमेव एतस्य अध्यायस्य आरम्भः इति भाष्यम् भाष्यस्य पठने एव अर्थावगमनं भवति इति चिन्तयामि नो चेदपि वयम् इदानीम् अवगतवन्तः स्युः इत्युक्ते किं वदति अत्र सप्तमे अध्याये सूचिते द्वे प्रकृतिः सप्तमे अध्याये प्रकृति द्वयं सूचितमस्ति तत्र त्रिगुणात्मिका अष्टधा भिन्ना एका प्रकृतिः प्रथमं तस्य नाम किम् अपरा संसार हेतुत्वात् कारणं किं संसारस्य हेतु सा एव प्रकृतिः अपरा प्रकृतिः एव संसारस्य हेतु अन्यत् किं परा च अन्या जीवभूता क्षेत्रज्ञलक्षणा ईश्वरात्मिका याभ्यां प्रकृतिभ्याम् ईश्वरो जगदुत्पत्तिस्थितिलय हेतुत्वं प्रतिपद्यते तत्र क्षेत्रज्ञलक्षण प्रकृतिद्वय निरूपणद्वारेण तद्वतः ईश्वरस्य तत्त्वनिर्धारणार्थं क्षेत्राध्यायः आरभ्यते एवम् उक्त्वा एव एतस्य अध्यायस्य आरम्भः अस्ति इत्युक्ते क्षेत्रज्ञयोः अवगमनाय तत्र सप्तमे अध्याये चतुर्थ पंचम श्लोकेषु यदुक्तं किमुक्तं तत्र अपरा प्रकृतिः परा प्रकृति तद् किम् अपरा इत्युक्ते कर्मफल कारणेन निष्पन्नं यद् अपरा प्रकृतिः तदेव शरीरम् इति वदति तदेकं द्वितीयं किमस्ति परा प्रकृतिः तत्र जीवभूतं यदस्ति चैतन्यं यदस्ति तदेव परा प्रकृतिः इति उक्तं पुनः अपि भाष्ये विवरणं करोति अतीतानन्तराध्याये च तत्युक्ते तदनन्तरं 12 13 इत्यादि स्थानेषु अद्वेष्टा सर्वभूतानां किल अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च इत्यादिना यावत् अध्याय परिसमाप्ति तावत् तत्र 12 अध्याये तावत् तत्त्वज्ञानिनां सन्यासिनां निष्ठा यथा ते वर्तन्ते इति एतद् उक्तं केन पुनः ते तत्त्वज्ञानेन युक्ताः यथोक्तधर्माचरणात् भगवतः प्रियाः भवन्ति इति एवमर्थः च अयम् अध्यायः आरभ्यते पुनः अपि किं वदति
गताध्याये इत्युक्ते द्वादशः अध्याये सर्व जीवजन्तुषु द्वेषं विना इति आरम्भं ततः आरभ्य संपूर्ण अध्यायस्य समाप्तिपर्यन्तं तत्त्वज्ञानिः इत्युक्ते सन्यासी यः तस्य निष्ठा तस्य धर्मः कथं भवति इति विवरणं कृतवन्तः। केन कारणेन ते भगवतः प्रियाः भवन्ति इति तत्र विवरणं कृतवन्तः। तत् किम् इति पुनः स्पष्टीकर्तुमेव एतस्य अध्यायस्य आरम्भं करोति इति वदति। पुनः अपि वदति प्रकृतिः च त्रिगुणात्मिका सर्वकार्यकरणविषयाकारेण परिणता पुरुषस्य भोगापवर्गार्थ कर्तव्यतया देहेन्द्रियाद्याकारेण संहन्यते सः अयं संघातः इदं शरीरम् इति एतत्। तत्र इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। तत्र इदं शरीरम् इति किमर्थं वदति इति वदति। त्रिगुणात्मिका प्रकृतिः अस्ति खलु, तदेव प्रकृतिः च त्रिगुणात्मिका। भाष्ये एवमेव लिखितमस्ति। त्रिगुणात्मिका अस्ति एषा प्रकृति। देहः इन्द्रियः विषयः। इन्द्रियविषयः पुरुषस्य भोगानुभवस्य तदनन्तरं मोक्षस्य प्रवृत्तिनिमित्तं यदस्ति तस्य नाम देहम्। तदेव देहम् इति वदति। तस्य समुच्चयम् इत्युक्ते इन्द्रियाणाम् अनन्तरं यद् शरीरम् अस्ति तत् सम्पूर्णं मिलित्वा एव देहः इति वदति। तदेव शरीरम् इत्युक्ते पश्यतु प्रकृतिः च त्रिगुणात्मिका सर्वकार्यकरणविषयाकारेण परिणता पुरुषस्य भोगापवर्गार्थ कर्तव्यतया देहेन्द्रियाद्याकारेण संहन्यते सः अयं संघातः इदं शरीरम् इति वदति। किमर्थं किं शरीरम् इति वदति? त्रिगुणात्मिका सर्वकार्यकरण विषयाकारेण परिणता पुरुषस्य भोगापवर्गार्थ भोगः अपवर्ग इत्युक्ते मोक्षम् तस्य कर्तव्यतया देहेन्द्रियाद्याकारेण संहन्यते। तस्य नाम एव क्षेत्रम् अथवा शरीरम् इति वदति। एतावत् शाङ्करभाष्ये अस्ति श्लोकस्य आरम्भात् पूर्वम्। अनन्तरं श्लोकः अस्ति। श्लोकं वयं पठितवन्तः, सामान्य अर्थं दृष्टवन्तः। कथम् आत्मविषये भवति चेत् भगवत्पादैः भाष्यं क्रियते इति पश्यतु। इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञैति तद्विदः। भाष्यम् अस्ति। इदं सति सर्वात्मना उक्तं विशिनष्टि शरीरम् इति। हे कौन्तेय क्षतत्राणात् क्षतात् क्षरणात् क्षेत्रवत् वा अस्मिन् कर्मफल निष्पत्तेः क्षेत्रम् इति शब्दः एवं शब्दपदार्थकः क्षेत्रम् इति एवम् अभिधीयते कथ्यते। क्षेत्रम् इति किमर्थं वदति?
इति विवरणं करोति। तत्र इदम् इति एकपदमस्ति किल, तत् सर्वनामशब्दत्वेन उक्तमस्ति, सर्वनामशब्दमेव किल इदम्। तद् समग्रवस्तूनामपि सूचनां करोति। शरीरस्य विषये तद् पृथक् दर्शयति इति कारणेन हे अर्जुन क्षतात् त्राणनं करोति तद्वा अथवा कष्टतः हानितः रक्षणं करोति इति कारणेन वा तद् क्षयं प्राप्नोति इति कारणेन वा नाशं प्राप्नोति इति कारणेन वा लुप्तं भवति इति कारणेन वा अथवा कर्मफलप्रदानं तत्रैव भवति इति कारणेन वा क्षेत्रम् इति वदति। कथं कथं वदति इति पश्यतु। क्षेत्रम् इति कथं कथं वदति, पुनः अपि एकवारं भाष्ये पश्यतु। इदं सतिः सर्वात्मना उक्तं विनष्टि शरीरम् इति नाशं भवति इति कारणेन हे कौन्तेय क्षतत्राणात् क्षतात् क्षरणात् क्षेत्रवत् वा अस्मिन् कर्मफलनिष्ठापत्ते क्षेत्रम् इति भिन्न भिन्न कारणानि वदति। इति शब्दः एवं शब्दपदार्थकः क्षेत्रम् इति एवम् अभिधीयते। पुनः अपि भाष्ये वदति एतत् शरीरं क्षेत्रं यो वेत्ति, एतत् शरीरं कः क्षेत्रम् इति अवगच्छति, यो विजानाति आपादतलमस्तकम् इत्युक्ते सम्पूर्ण शरीरं पादतः मस्तकपर्यन्तं ज्ञानेन विषयीकरोति। अनन्तरं स्वाभाविकेन औपदेशिकेन वा वेदनेन विषयीकरोति। विभागशः तं वेदितारं प्राहुः कथयन्ति क्षेत्रज्ञः इति। इति शब्दः एवं शब्दपदार्थकः एव पूर्ववत् क्षेत्रज्ञः इति एवं आहुः। के तद्वितः तौ क्षेत्र क्षेत्रज्ञौ ये विदन्ति विजानाति ते तद्वितः। क्षेत्रज्ञः इति पुनः भाष्ये वदति किम् इति। क्षेत्रं किम् इति उक्तं, क्षेत्रं किम् किम् इति उक्तमासीत् पूर्वं, तत्र पूर्वं सम्यक् विवरणं कृतवन्तः। शरीरस्य विषये अर्जुन पूर्वं क्षेत्रं किम् इति अवगच्छामः चेत् क्षेत्रज्ञः किम् इति अवगमनं सरलमस्ति। क्षताद् त्राणनं करोति इति कारणेन वा अथवा हानिः भवति किल, क्षयः भवति, कष्टं भवति, ततः रक्षणं करोति इति कारणेन वा तत् सम्पूर्णतया लुप्तः भवति, नष्टं भवति इति कारणेन वा किञ्चित् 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 लोपं प्राप्नोति इति कारणेन वा क्षेत्रम् इति वदति। अनन्तरमपि एकं वदति कर्मफलप्रदानं करोति, तत् कर्मफलं ददाति, कर्मफल अनुभवार्थमेव तद् क्षेत्रं वयं स्वीकुर्मः इति कारणेन वा इति बहुविध रीत्या तस्य क्षेत्रम् इति नाम अभवत् इति वदति। तद् इदम् इति किमर्थं वदति इत्यपि विवरणं कृतवन्तः। अनन्तरं क्षेत्रज्ञः किम् इति वदति। एतस्य शरीरस्य क्षेत्रम् इति कस्य बोधः अस्ति अथवा कः अवगच्छति। पादतः मस्तकपर्यन्तम् आपादचूडं तस्य ज्ञानस्य विषयः भवति अथवा स्वभावः भवति। एवमेव कार्यं करोति चेत्
शिक्षणतः यद् प्राप्तं तेन ज्ञानेन वा अथवा स्वयमेव अवगमनेन वा तादृश अवगमनं कस्य भवति, तादृश प्रवृत्तिः केन क्रियते, ततः भिन्नं यदस्ति, यद् यः विषयः अस्ति सः विषयः तस्य नाम क्षेत्रज्ञः इति। तद् ज्ञानमेव क्षेत्रज्ञः इति अवगमनम्। अत्रापि इति शब्दस्य एवम् इत्येव अर्थः अस्ति। इत्युक्ते अत्र क्षेत्रज्ञः इत्युक्ते यः अवगमनं प्राप्नोति सः, यः अवगच्छति, यस्य ज्ञानं भवति सः इत्यर्थः। क्षेत्रस्य क्षेत्रज्ञस्य च अवगमनं कस्य अस्ति, सः एव यथार्थज्ञानी इति वदति। भाष्यं पुनः एकवारं पठामि। एतत् शरीरं क्षेत्रं यो वेत्ति विजानाति आपादतलमस्तकं ज्ञानेन विषयीकरोति स्वाभाविकेन औपदेशिकेन वा, इत्युक्ते स्वाभाविकेन च स्वभावरीत्या स्वयमेव अवगच्छति, औपदेशिकेन वा केनापि पाठितं, केनैव उपदेशकारणेन अवगतं वा वेदनेन इत्युक्ते अवगमनेन विषयीकरोति विभागशः तं वेदितारं प्राहुः कथयन्ति क्षेत्रज्ञः इति। अत्रापि इति शब्दः एवं शब्दपदार्थकः एव पूर्ववत्। क्षेत्रज्ञः इति एवम् आहुः के तद्विदः तौ क्षेत्रक्षेत्रज्ञौ ये विदन्ति विजानन्ति ते तद्विदः। पुनः अभिभाष्ये वदति एवं क्षेत्रक्षेत्रज्ञौ उक्तौ किम् एतावन्मात्रेण ज्ञानेन ज्ञातव्यौ इति न इति उच्यते। एवं क्षेत्रं किम् इति, क्षेत्रज्ञः कः इति उक्तवन्तः। तदनन्तरम् एतेन ज्ञानेन सर्वम् अवगच्छति वा न इति वदति किल। एवं क्षेत्रक्षेत्रज्ञौ उक्तौ, क्षेत्रं किम् इति, क्षेत्रज्ञः कः इति उक्तवन्तः। तदनन्तरं किम् एतावन्मात्रेण ज्ञानेन ज्ञातव्यौ इति, एतावत् ज्ञानेन यद् ज्ञातव्यं तद् ज्ञातं वा इति पृच्छति। न इति उच्यते, न इति वदति। तदेव एतस्य शाङ्करभाष्ये बहुविस्तरेण तद् दत्तमस्ति। क्षेत्रं किं, क्षेत्रज्ञः कः, पराविद्या अपराविद्या इति पूर्वं पठितवन्तः। तदनुसृतम् एव क्षेत्रं कः, क्षेत्रज्ञः कः इति विवरणं कृत्वा क्षेत्रज्ञस्य क्षेत्रस्य अवगमनं भवति चेत् यद् ज्ञातव्यं तत् सर्वं ज्ञातम् इति अर्थः अस्ति वा न इति उक्त्वा अग्रिमश्लोकं वदति। किं वदति? क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं वतं मम। पुनः अपि श्लोकं पठामः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं वतं मम। पदच्छेदः क्षेत्रज्ञं च अपि मां वेत्ति, वेत्ति इत्युक्ते अवगच्छति इत्यर्थः। सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोः ज्ञानं यत् तत् ज्ञानं मतं मम इति तस्य पदच्छेदः। अनन्तरं तस्य सामान्य अर्थावगमनानन्तरं वयं तस्य शाङ्करभाष्यं पश्यामः। भाष्ये तत्र किञ्चित् किम् अगाधतया चिन्तनं चलति। यावत् अवगमनं भवति तावत् भवतु। अनन्तरं अस्माकं चिन्तनेन मननेन तत्र स्पष्टीकर्तुं शक्नुमः।
क्षेत्रज्ञं क्षेत्रविदं क्षेत्रज्ञः इत्युक्ते कः अर्थः इति वदति अत्र क्षेत्रज्ञम् इत्युक्ते क्षेत्रविदं क्षेत्रं किम् इति कः अवगच्छति शरीरं किम् इति कस्य अवगमनं भवति एतस्य अन्तरङ्गे विद्यमान क्षेत्रज्ञः इत्यर्थः अन्तरङ्गे इति अत्र लिखितं नास्ति अवगमनाय मया उक्तम् अस्माकम् अवगमनम् एतत् क्षेत्रम् इति कः अवगच्छति इत्यर्थः एतत् शरीरम् इति कः अवगच्छति इत्यर्थः मम शरीरम् इति अहं वदामि किल तत्र मम इत्युक्ते अहं कः तत्र सः एव क्षेत्रज्ञः इदं शरीरं क्षेत्रविदं च अपि मां वेत्ति जानाहि अवगच्छति सर्वक्षेत्रेषु सकलशरीरेषु एतत् शरीरे एकः क्षेत्रज्ञः अस्ति किल तादृशरीत्या सर्वशरीरेषु अपि यः अस्ति इति यस्य अवगमनं भवति तत् सर्वं समानमेव इति यस्य अवगमनं भवति भारत अर्जुन क्षेत्रक्षेत्रज्ञयोः शरीर तद्विदोः शरीरं किं तस्य ज्ञानं यस्य अस्ति तत् शरीरम् अवगच्छति इति एकः तद्वयोः क्षेत्रक्षेत्रज्ञयोः ज्ञानं बोधः यत् तत् ज्ञानम् इत्युक्ते पुनः बोधः मतम् अभिमतिः इति मम अभिमतिः इति मम अभिप्रायः अन्वयः भारत सर्वक्षेत्रेषु क्षेत्रज्ञं च अपि मां विद्धि यत् क्षेत्रक्षेत्रज्ञयोः ज्ञानं तत् ज्ञानं मतं मम किं ज्ञानमिति वदति क्षेत्रः क्षेत्रं क्षेत्रज्ञः इति अवगमनं तदनन्तरं सर्वक्षेत्रेषु अपि विद्यमानक्षेत्रज्ञः कः अस्ति तस्य अवगमनम् एतत् भवति चेत् ज्ञानं भवति इत्येव मम अभिप्रायः इति भगवान् वदति क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम श्लोकं सम्यक् पठामः चेत् तस्य सामान्यः अर्थः तत्र एव अस्ति किन्तु तत्र एकैकपदस्य अवगमनं साक्षात् भवेत् तात्पर्यं किमस्ति हे भारत हे अर्जुन सकलशरीरेषु क्षेत्रविदम् अपि मां जानीहि सर्वक्षेत्रेषु अपि विद्यमानः क्षेत्रं किम् इति यः अवगच्छति सः अहमेव इति अवगच्छतु सकलशरीरेषु क्षेत्रविदम् इत्युक्ते क्षेत्रज्ञं क्षेत्रं किम् इति यः जानाति सः अपि मां जानीहि ते अपि माम् अवगच्छन्ति शरीर तद्विदोः बोधः शरीरस्य अनन्तरं तस्य अवगमनं यः प्राप्नोति तस्य क्षेत्रस्य क्षेत्रज्ञस्य ज्ञानं शरीरस्य अनन्तरं शरीरं यः अवगच्छति तस्य विषये ज्ञानम् एव बोधः इति मम अभिमतं तस्य नाम एव बोधः इति एव मम अभिप्रायः पश्यतु क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम एवमेव उक्त्वा तस्य भाष्यं किम् अस्ति इति चिन्तयामः इतः आरभ्य किञ्चित् अधिकम् एव भाष्यं लिखति कारणं तस्य विवरणं कृत्वा अवगमयितुं प्रयत्नं करोति तत्र किम् उक्तं श्लोके यदुक्तं तद् अवगच्छामः चेत् भाष्ये कथं विवरणं करोति इत्यपि अवगमनं सरलमस्ति हे अर्जुन सर्वक्षेत्रेषु सर्वेषु शरीरेषु यः अस्ति क्षेत्रज्ञः तम् अवगच्छतु क्षेत्रविषये क्षेत्रज्ञविषये
യത് ജ്ഞാനമസ്തി തദേവ യഥാർത്ഥ ജ്ഞാനം. ക്ഷേത്രം കിം ഇതി അവഗമനം കഥം ഭവതി? തസ്യ അന്തേ യഹ ക്ഷേത്രജ്ഞഃ അസ്തി തേന ഏവ ഏതത് ക്ഷേത്രം ഇതി അവഗച്ഛതി. ഇല്ല, മമ ശരീരം ഏതദസ്തി, ഏതത് കിമർത്ഥം ആഗതമസ്തി ഏവം? കർമ്മഫല പ്രാപ്തി നിമിത്തം മയാ കൃത കർമാനുസൃതമേവ അഹം ഏതാദൃശ ശരീരം പ്രാപ്തവാൻ. തത് ഏതത് ശരീരമസ്തി യത് ഫലം പ്രാപ്നോതി തദർത്ഥം മയാ സ്വീകൃതം യത് ശരീരമസ്തി തത് ക്ഷേത്രം ഇതി അവഗമനം. അനന്തരം കിമവഗന്തവ്യം? സാദൃശേഷു ശരീരേഷു യത് അസ്തി ഇദാനിം യഹ അസ്തി സഹ ക്ഷേത്രജ്ഞഃ തസ്യ ക്ഷേത്രസ്യ ക്ഷേത്രജ്ഞയോः സ്പഷ്ടജ്ഞാനം യസ്യ ഭവതി തത് ഏവ യഥാർത്ഥ ജ്ഞാനം ഇതി ഉക്ത്വാ തസ്യ ഭാഷ്യം പശ്യതു. ക്ഷേത്രജ്ഞം യഥോക്തലക്ഷണം ച അപി മാം പരമേശ്വരം അസംസാരിണം വിദ്ധി ജാനീഹി സർവക്ഷേത്രേഷു യഹ ക്ഷേത്രജ്ഞോ ബ്രഹ്മാദിസ്തംഭപര്യന്ത അനേക ക്ഷേത്രോപാധി പ്രവിഭക്തഃ തം നിരസ്ത സർവോപാധിഭേദം സദസദാദി ശബ്ദപ്രത്യയാഗോചരം വിദ്ധി ഇതി അഭിപ്രായഃ. കിം വദതി അത്ര? ക്ഷേത്രജ്ഞം യഥോക്തലക്ഷണം ച അപി മാം പരമേശ്വരം അസംസാരിണം വിദ്ധി ജാനീഹി. ഇത്യുക്തെ തസ്യ അർത്ഥഃ സർവക്ഷേത്രേഷു പൂർവം യദുക്തം താദൃശ ലക്ഷണസഹിതം ഏതസ്യ സംസാര ചക്രസ്യ വിധേയഃ ന ഭവതി താദൃശഃ പരമേശ്വരഃ തദപി അഹമേവ. ഇത്യുക്തെ സഹ ഏവ പരമേശ്വരഃ കാ ക്ഷേത്രജ്ഞഃ. താദൃശ അവഗമനം ഭവതു ഇത്യർത്ഥഃ. പ്രഥമം യഹ ക്ഷേത്രജ്ഞഃ ബ്രഹ്മാദി തൃണപര്യന്തം അനേകവിധ ശരീരരൂപസ്യ ഉപാധി മധ്യേ ഭിന്നം ഭിന്നം വയം പശ്യാമഃ. ഇത്യുക്തെ ക്ഷേത്രരൂപേണ തൃണം അഥവാ മൃഗഃ അഥവാ പശുഃ അഥവാ മനുഷ്യഃ ഭിന്ന ഭിന്ന രൂപേണ വയം പശ്യാമഃ. കാരണം കിം ഭിന്ന രൂപേണ? കാരണേന ഉപാധി രൂപേണ ഭിന്ന ഭിന്ന രൂപേണ വയം പശ്യാമഃ. സഹ അപി തദേവ ക്ഷേത്രം തദപി അഹമേവ തസ്യ സർവോ ഉപാധിഭേദസ്യാപി അതീതരൂപേണ യദ്വസ്തി തദേവ ക്ഷേത്രജ്ഞഃ ഇതി അപി വദതി. ക്ഷേത്രം കിം ക്ഷേത്രജ്ഞഃ കഃ ഇതി വദതി. പശ്യതു. ക്ഷേത്രജ്ഞം യഥോക്തലക്ഷണം ച അപി മാം പരമേശ്വരം അസംസാരിണം വിദ്ധി ജാനീഹി സർവ ക്ഷേത്രേഷു യഹ ക്ഷേത്രജ്ഞോ ബ്രഹ്മാദി സ്തംഭ പര്യന്ത അനേക ക്ഷേത്രോപാധി പ്രവിഭക്തഃ തം നിരസ്ത സർവോപാധി ഭേദം സദസദാദി ശബ്ദ പ്രത്യയാഗോചരം വിദ്ധി ഇതി അഭിപ്രായഃ. കഥം അവഗമനം ഭവതി ഇതി വിവരണം കരോതി. പുനഃ വദതി. ഹേ ഭാരത യസ്മാത് ക്ഷേത്രജ്ഞേശ്വര യഥാത്മവ്യതിരേകേണ ന ജ്ഞാനഗോചരം അന്യത അവശിഷ്ടം അസ്തി. തസ്മാത് ക്ഷേത്രജ്ഞയോഃ ജ്ഞേയഭൂതയോഃ യത് ജ്ഞാനം ക്ഷേത്രജ്ഞൗ യേന ജ്ഞാനേന വിഷയീക്രിയത്തെ തത് ജ്ഞാനം സമ്യക് ജ്ഞാനം ഇതി മതം അഭിപ്രായഃ മമ ഈശ്വരസ്യ വിഷ്ണോഃ. ഭഗവതः അഭിപ്രായः കः इति वदति. अत्र भाष्यं पठामः चेत् तस्य शैलीकारणेन अवगमनं भवति वा इति न जाने. तत्र किं भवति? क्षेत्रं किम् इति उक्तं, क्षेत्रज्ञः कः इति उक्तं.
അല്ലെ? ക്ഷേത്രം കിമ്മിതി യഹ അവഗച്ഛതി, ഏതത് മമ ശരീരമിതി യഹ അവഗച്ഛതി തദേവ ക്ഷേത്രജ്ഞഃ. അനന്തരം ഏതദേവ പൂർണ്ണജ്ഞാനം വാ? ക്ഷേത്രം ഇതി ജാനാതി ക്ഷേത്രജ്ഞഃ ഇതി ജാനാതി ചേത് പൂർണ്ണജ്ഞാനം അഭവത് വാ? ന. കിം ഇതി വദതി? ക്ഷേത്രജ്ഞയോः വിഷയെ യസ്യ ജ്ഞാനം ഭവതി, യത് ജ്ഞാനം ഭവതി തദേവ ജ്ഞാനം പൂർണ്ണജ്ഞാനം ഇതി വദതി. ഹേ ഭാരത, ക്ഷേത്രം ക്ഷേത്രജ്ഞഃ ഇത്യുക്തെ ശരീരം ഈശ്വരഃ, തസ്യ അവഗമനം യഥാർത്ഥ പ്രകൃതിഃ വ്യതിരേക കാരണേന ഏതയോः വ്യത്യാസഃ ഏതയോः ഭേദഃ തത് തസ്യ അവഗമനം കിമപി അവശേഷഃ ന ഭവതി. ക്ഷേത്രജ്ഞയോः അവഗമനേന യത് ജ്ഞാനം ഭവതി തേന തത് ജ്ഞാനം യദസ്തി തദേവ സമ്യക് ജ്ഞാനം ഇതി വദതി. തദേവ ഭഗവതഃ അഭിപ്രായഃ ഇതി വദതി. പ്രഥമം ക്ഷേത്രം ഇതി കിം ഇതി അവഗന്തവ്യം, ക്ഷേത്രജ്ഞഃ കിം ഇതി അവഗന്തവ്യം. ക്ഷേത്രം കിം? ക്ഷേത്രം ഇത്യുക്തെ കർമ്മഫല അനുഭവാർത്ഥം വയം ഏകമേകം ശരീരം സ്വീകുർമഃ, തദേവ ക്ഷേത്രം ഇതി വദതി. തത് കിം കാരണേന അഥവാ കേന കാരണേന ക്ഷേത്രം ഇതി നാമാഗതം? തസ്യ നാശഃ ഭവതി ഇതി കാരണേന അഥവാ ലോപഃ ഭവതി ഇതി കാരണേന ഭിന്ന ഭിന്ന കാരണേന ക്ഷേത്രം ഇതി വയം വക്തും ശക്നുമഃ ഇതി സ്പഷ്ടീകൃതവാൻ. തദനന്തരം ക്ഷേത്രജ്ഞഃ കഃ ഇതി വദതി. ഏതത് ക്ഷേത്രം ഇതി യഃ അവഗച്ഛതി സഹ ഏവ ക്ഷേത്രജ്ഞഃ ഈശ്വരഃ ഇത്യർത്ഥഃ. തദനന്തരം വദതി ഇദാനീം പൂർണ്ണജ്ഞാനം ഭവതി വാ? ക്ഷേത്രം കിം ഇതി ജാനാതി ക്ഷേത്രജ്ഞഃ കഃ ഇതി ജാനാതി ചേത് അവഗമനം ഭവതി വാ? ന. മമ അഭിപ്രായഃ കഃ ഇത്യുക്തെ ഭഗവാൻ വദതി. മമ അഭിപ്രായഃ കഃ ഇത്യുക്തെ ക്ഷേത്രജ്ഞയോः വിഷയെ യത് ജ്ഞാനമസ്തി തദേവ ജ്ഞാനമസ്തി പൂർണ്ണജ്ഞാനം ഇതി വദതി. തത്ര ജ്ഞാതാ ഭിന്നം ജ്ഞാനം ഭിന്നം ഇതി നാസ്തി, തദേവ വക്തും കഷ്ടമനുഭവാമഃ വയം. തത്ര ജ്ഞാനമേവ അവഗമനമേവ അവഗമനം. തത്ര ഏതദ് അവഗതവാൻ ഇതി അവഗമനം നാസ്തി ഇത്യർത്ഥഃ. പുനഃ അപി ഭാഷ്യം ലിഖതി. നനു സർവക്ഷേത്രേഷു ഏകഃ ഏവ ഈശ്വരോ ന അന്യഃ തദ്വ്യതിരിക്തോ ഭോക്താ വിദ്യത്തെ ചേത് തതഃ ഈശ്വരസ്യ സംസാരിത്വം പ്രാപ്തം. ഈശ്വര വ്യതിരേകേണ വാ സംസാരിണഃ അന്യസ്യ അഭാവാത് സംസാരഭാവ പ്രത്യംഗ തത് ച ഉഭയം അനിഷ്ടം ബന്ധ മോക്ഷ തദ്വേതു ശാസ്ത്രാനർത്ഥവാക്യ പ്രസംഗാത് പ്രത്യക്ഷാദി പ്രമാണ വിരോധാത് ച പ്രത്യക്ഷേണ താവത് സുഖദുഃഖ തദ്ഹേതു ലക്ഷണ സംസാര ഉപലഭ്യത്തെ ജഗദ്വൈചിത്ര്യോപലബ്ധേഃ ച ധർമാധർമ്മ നിമിത്ത സംസാര അനുമീയത്തെ. സർവം ഏതത് അനുപപന്നം ആത്മൈശ്വര്യൈകത്വേ. കേന കാരണേന ഇതി വിവരണം കരോതി. ഏക പ്രമാണം അഥവാ ഏകം സിദ്ധാന്തം യഥാ വദതി തസ്യ പൂർവപക്ഷിണഃ വിരോധപക്ഷിണഃ കിം കിം പൃച്ഛന്തി തസ്യ ഉത്തരം വക്തവ്യം. കേന പ്രമാണേന ഏതത് വദതി ഇതി വക്തവ്യം. താദൃശ കാര്യാണി സർവം അത്ര വിവരണം കരോതി. കിം ഇത് അസ്തി? സർവശരീരേഷു അപി നനു സർവക്ഷേത്രേഷു ഏകഃ ഏവ ഈശ്വരഃ. പശ്യതു, സർവശരീരേഷു അപി ഭോക്തൃരൂപേണ ഈശ്വരഃ ഏകഃ ഏവ. തദ് വിന അന്യത് കിമപി നാസ്തി ഇതി വദതി ചേത് ഈശ്വരഃ സംസാരേ സംബന്ധിതഃ ഭവതി കില ഇതി പൃച്ഛതി. ഈശ്വര
തഹ ഭിന്നം സംസാരി അന്യത് നാസ്തി ചേത് സംസാരമേവ ന ഭവതി തേന കാരണേന ഏതത് സ്വീകർത്തും ന ശക്യതേ ഏതാദൃശ കഥനം ഇതി വദതി. കിന്തു തത്ര ബന്ധഃ മോക്ഷഃ തസ്യ കാരണം താദൃശാസ്ത്രം യദസ്തി ബന്ധ മോക്ഷ ഇത്യാദി പാഠയതി കില തത്സർവം നിരർത്ഥകം ഭവതി കില ഇതി വദതി. തത് അപി ന തസ്യ വിരോധം ഭവതി ബന്ധസ്യ മോക്ഷസ്യ നിരർത്ഥകം ഭവതി ഇതി ന. സുഖം ദുഃഖം തസ്യാപി കാരണം. തസ്യ കാരണം കിമസ്തി ഏതത് സംസാരം. ഇത് ഏതത് വയം അനുഭവാമः ഖലു. സുഖം അനുഭവാമः ദുഃഖം അനുഭവാമः. തസ്യ കാരണാനി യത് സന്തി താദൃശ ഏതസ്യ ലോകസ്യാപി അവഗമനം അസ്മാകമസ്തി. അത്രത്യ വൈചിത്ര്യം യഥാ വിചിത്രതാം വയം കാണുമः ധർമാധർമ്മം ഏതത് സർവം വയം അനുഭവാമः കില. ആത്മാ ഈശ്വരः ഏകः ചേത് ഏതത് സർവം സാമാന്യം ന ഭവതി ഖലു ഇതി ഭാഷ്യെ വിവരണം കരോതി. ഇത്യുക്തെ ശരീരമേകം ക്ഷേത്രമേകം ക്ഷേത്രജ്ഞഃ ഏകം ഏതയോः ദ്വയോः ജ്ഞാനം യത്ര ഭവതി സഹ ബോധഃ ഭിന്നഃ ഇതി. ഏതത്രയം അത്ര സ്പഷ്ടീക്രിയത്തെ. സാമാന്യതയാ കിം ഭവതി ക്ഷേത്രജ്ഞഃ ഏവ സഹ ഇതി വദതി ചേത് ഏതസ്യ സർവസ്യ ഇദാനീം യദ്യദുക്തം തസ്യ സർവസ്യ ഉത്തരം ന മിളതി ഖലു ഇതി പൃച്ഛതി. അവഗതം ഇതി ചിന്തയാമി. नो चेत् किञ्चित् समयपर्यन्तं ध्यानपूर्वं चिन्तयतु. क्षेत्रम् इति एकं, क्षेत्रज्ञः इति एकं. पूर्वं वदति क्षेत्रं क्षेत्रज्ञः इति अवगमनं भवति चेत् एतदेव सम्पूर्णज्ञानम् इति चिन्तयति. किन्तु तद् न. क्षेत्रं किम् इति अवगच्छतु. क्षेत्रं किं? कर्मफल अवगमनाय कर्मफल भोक्तृत्वनिमित्तं स्वीकृत शरीरं क्षेत्रमस्ति. तस्य क्षेत्रमिति नाम केन कारणेन आगतं तत्सर्वम् उक्तवन्तः. तदनन्तरं क्षेत्रज्ञः इत्युक्ते एतस्य अन्तरङ्गे यः अस्ति तस्य कारणीभूतरूपेण स्थित्वा एतत् कार्यं करोति सः एव क्षेत्रज्ञः इति वदति. सम्पूर्णज्ञानम् अभवत् वा एतेन इति पृच्छति. न. क्षेत्रमेकं क्षेत्रज्ञः एकः इति यस्य बोधः भवति तद् बोधमेव यथार्थज्ञानम् इति वदति. सामान्यम् अवगमनं भवति इति चिन्तयामि. नो चेत् के दोषाः भवन्ति इत्येव पूर्वम् उक्तं. सुखं दुःखम् इत्यादि न अवगम्यते. ईश्वरः एव एतत् सर्वम् इति वदति चेत् अन्यत् किमपि बोधः एव नास्ति चेत् तस्य कारणं किम् इति अवगन्तुं न शक्नुमः इत्यादि कारणानि उक्त्वा अनन्तरं तस्य उपनिषत्तः श्रुतिप्रामाण्यं पश्यति. न ज्ञानाज्ञानयो अन्यत्वेन उपपत्तेः. तत्र वेदे एवमस्ति. एतद् सम्यक् न. ज्ञानम् अज्ञानവും भिन्नं भिन्नम् इति कारणेन एतत् सर्वं कथं भवति इति प्रश्नः. तस्य कठोपनिषत् मध्ये दूरमेते विपरीते विशूचि अविद्याया च विद्येति ज्ञाता. अनन्तरमपि अस्ति यथा च तयोः विद्या विद्या विषययोः बलभेदः अपि विरुद्धो निर्दिष्टः. पुनः अपि अन्यत्र श्रेयश्च प्रेयश्च एतद् कठोपनिषत् मध्ये अस्ति एतद्द्वयमपि. इति विद्या विद्यविषयश्रेयः प्रेयः तु अविद्याकार्यम् इति. अविद्या इति एकं विद्या इति एकम्. एतद् द्वयमपि अविद्या विद्या इति द्वयमपि भिन्नमस्ति. कारणं किं? विपरीतलक्षणं प्रति एव तद् नयति इति श्रुति. विद्या अविद्या तस्य विपरीतफलं किमस्ति? विद्याकारणेन मोक्षं प्राप्नोति, अविद्याकारणेन भोगं प्राप्नोति. एतदपि परस्परविरुद्धं. श्रेयः प्रेयः विद्यालक्षणं मोक्षमेव,
അവിദ്യാലക്ഷണം ഭോഗമേവ ഇത്യാദി സർവ വിവരണ കാരണേന ക്ഷേത്രം ക്ഷേത്രജ്ഞഃ ഇതി ജ്ഞാനം കേവലം ന ക്ഷേത്രജ്ഞയോः അവഗമനം യഃ കരോതി സഹ ഏവ ബോധഃ ബോധഃ ഇതി വദതി. യഥാ ച വ്യാസഃ വ്യാസഃ മഹാഭാരതേ അപി വദതി ഏതത് ദ്വാവിമാവധ പന്ഥാനൗ ഇത്യാദി ഇമൗ ദ്വാവേവ പന്ഥാനൗ മാർഗദ്വയം ഇതി ഭഗവാൻ വേദവ്യാസഃ അപി വദതി. ദ്വേ നിഷ്ഠേ ഭഗവതാ വ്യാസേന ഉക്തം. മഹാഭാരതേ ശാന്തിപർവേ മാർഗദ്വയമപി വദതി. एतत् मार्गद्वयमेव अस्ति इत्यपि वदति. तदेव गीतायामपि अत्र निष्ठारूपेण वदति. अविद्या च सह कार्येण विद्यया हातव्या इति श्रुतिस्मृतिन्यायेभ्यः अवगम्यते. कथमेवम् अवगच्छामः? वयं चिन्तयित्वा एवम् अवगमनं कर्तुं शक्नुमः. तावत् तादृश अवगमनं न भवति चेत्, अन्तरङ्गे तादृश अवगमनं न भवति चेत् किं? पुराणेषु श्रुतिमध्ये स्मृतिमध्ये सर्वत्र एतद् उक्तमस्ति. तत्र यद् उक्तम् इति कारणेन वयम् अवगन्तुं शक्नुमः. श्रुति स्मृति तत्रत्य युक्ति अविद्या एतत् विद्या एतद्वयमपि नष्टं भवेत्. बहु अगाधतया वदति. अविद्या केवलं न, विद्यापि एतद्वयमपि गच्छति. तद्वयमपि न अन्ततो गत्वा यत् भवति तद् भिन्नमेव ज्ञानम् इति वदति. अनन्तरं श्रुतयः तावत् श्रुति किं वदति? इह चेदवेदिरथ सत्यमस्ति न चेदिहा वेदिन्महति विनष्टिः. केनोपनिषत् मध्ये एव तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते अयनाय. एतत् श्वेताश्वतरोपनिषत् मध्ये अस्ति. विद्वान् न विभेति कुतश्चन तैत्तिरीयोपनिषत् मध्ये अस्ति. सर्वत्र एतस्य विवरणं कृतमस्ति. श्रुति मध्ये तत्र यद्यद् उपनिषत्सु उक्तं तत् सर्वम् उदाहरणत्वेन उक्त्वा अभिदुषस्तु अथ तस्य भयं भवति. तैत्तिरीयोपनिषत् मध्ये यथेष्टम्. अनन्तरं शाङ्करभाष्ये तदेव यत्र यत्र उपनिषत् मध्ये यद् उक्तमस्ति तत् सर्वं स्वीकृत्य प्रदर्शयति. केवलम् एकवारं भाष्ये यद् उदाहरणत्वेन उक्तमस्ति तद् पठित्वा वयम् अग्रे गच्छामः. विवरण मास्तु इति चिन्तयामि. अविद्यायामन्तरे वर्तमानः कठोपनिषत् मध्ये ब्रह्मविद् ब्रह्मैव भवति. मुण्डकोपनिषत् मध्ये अन्योऽसौ अन्य अहमस्मि इति न सवेदः तथा यथा पशुरेवं सदेवानां. बृहदारण्योपनिषत् मध्ये आत्मविद् यः स इदं सर्वं भवति. बृहदारण्योपनिषत् मध्ये यदा चर्मवत् आकाशं. श्वेताश्वतरोपनिषत् मध्ये इत्याद्याः सहस्रशः एवं सहस्रस्थानेषु एतद् श्रुति मध्ये सूचितमस्ति. एवं श्रुतिवचनमस्ति. स्मृति मध्ये कुत्र कुत्र अस्ति? अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः समं पश्यन् हि सर्वत्र. एतत् सर्वं कुत्र वयं पठितवन्तः बहुत्र. एतत् सर्वं गीतायां पञ्चमध्याये 15 श्लोकः, 15 श्लोकः, पञ्चमध्याये 19 श्लोकः. तत्र सर्वत्र एषः अभिप्रायः उक्तः अस्ति. इत्युक्ते तत्र कः अर्थः? सर्वश्रुतिषु स्मृतिषु यद् वदति ज्ञानम् अज्ञानेन आवृतम् अस्ति इति कारणेन सर्वजीविनः मोहम् इति यदस्ति तत्र पतिताः.
സമദർശന മനസ്കഃ അസ്മിന്നേവ ലോകേ സംസാരസ്യ ജയം പ്രാപ്നുവന്തി. താദൃശജനാः അസ്മിന്നേവ ലോകേ ജനനമരണസ്യാപി അതീതാः ഭവന്തി. ते मां भगवान् वदति ते मां सर्वस्थानेषु अपि तुल्यरूपेण पश्यन्ति इत्यादि सम्पूर्णं विवरणं करोति. सर्पान्कुशाग्राणि यथोपदपानं महाभारते अस्ति. ज्ञात्वा मनुष्य परिवर्जयन्ति अज्ञानतस्तत्र पतन्ति केचित् ज्ञाने फलं पश्य यथा विशिष्टं. महाभारतं शान्तिपर्वे एतदस्ति. सर्पः अस्ति किल, दर्भ इति एकः तृणमस्ति, तस्य कूर्ताग्रं ततः सर्वं सर्प किमस्ति, दर्भायाः कूर्त इत्युक्ते दर्भायाः तीक्ष्ण अग्रं यदस्ति, कूपः इति यदस्ति, एतत् सर्वं भिन्नं भिन्नम् इति मनुष्यः अवगमनं प्राप्नोति. अनन्तरं ततः दूरं गच्छति, सर्पतः दूरं गच्छति, दर्भतः दूरं गच्छति. कारणं तद् सर्पस्य समीपं गच्छति चेत् दंशनं भवति इति जानीमः. दर्भायाः तद् गृह्णीमः चेत् तीक्ष्णाग्रम् इति कारणेन अत्र कर्तनं भवति इति अवगच्छामः. कूपस्य समीपं गच्छामः चेत् तत्र पतति चेत् जन्म समापनं भवति इति अवगच्छामः. एतादृश बहुविधकारणैः मनुष्यः ततः दूरं गच्छति. कथं दूरं गच्छति? एकैकस्थानस्य एकैकदोषः पृथक् एव अवगच्छति. किन्तु ज्ञानं विना ये तस्य समीपं गच्छन्ति ते तत्रैव जीवनं समापनं करोति. ज्ञानेन कः लाभः इति अत्र प्रतिपादितमस्ति. इतोपि एतस्य शाङ्करभाष्यम् अस्ति. वयं केवलम् अग्रिमवर्गे भाष्यम् एकवारं पठामः. किञ्चित् तत्र किम् उक्तम् इति सामान्य अर्थस्यापि चिन्तनं कुर्मः. वस्तुतया एतस्य सर्वम् अवगमनाय किं करणीयम् इत्युक्ते अनुभवः भवेत् किल, तदा एव अवगमनं भवति. तत्र अनुभवः अस्माकं नास्ति इति कारणेनैव तत्र विवरणं वयं पश्यामः. स्मृतिमध्ये किम् उक्तमस्ति, श्रुतिमध्ये किम् उक्तमस्ति इत्युक्ते पुराणेषु अथवा वेदे कुत्र कुत्र एतादृशम् उक्तमस्ति, एतत् ज्ञानं किम् इति तत्र उक्तमस्ति, पूर्णम् इति उक्तमस्ति वा इत्युक्ते अत्र किम् उक्तमस्ति, क्षेत्रं किम् अस्ति, क्षेत्रज्ञः कः अस्ति, एतदेव पूर्णज्ञानम् अभवत् वा इति चिन्तयति. न, इतोपि अग्रे क्षेत्रं क्षेत्रज्ञः इति तस्य भेदः यः अवगच्छति किल एकेन ज्ञानेन, तद् ज्ञानमेव यथार्थज्ञानम् इति मम मतम् इति भगवान् वदति. अज्ञाता ज्ञानम् इति यदस्ति किल, सामान्यविषयेषु यदस्ति तद् ज्ञानम् इत्युक्ते एतद् कूपः अस्ति, एतद् तृणमस्ति, एतद् एषः सर्पः अस्ति, एतादृशज्ञानमस्ति. तद् एकज्ञानमस्ति. तत् ज्ञानेन कः लाभः अस्ति, तेन ज्ञानेनैव अस्मिन् संसारे वयं जीवनं कर्तुं शक्नुमः. नो चेत् किं भवति, अज्ञानेन सर्पस्य समीपं गच्छति चेत् दंशनं प्राप्नोति, अथवा कूपे पतति चेत् जीवनस्य समापनं भवति. एतादृशम् अग्नि समीपं गच्छति चेत् औष्ण्यं भवति. एतत् सर्वम् अवगच्छति, तदपि ज्ञानमस्ति. किन्तु तद् ज्ञानम् अनन्तरम् अन्यत् ज्ञानमस्ति किल, एतत् ज्ञानयोः विषये यः बोधः अस्ति सः बोधः एव यथार्थबोधः इति भगवान् वदति. तदेव क्षेत्रज्ञं चाभिमां विद्धि सर्वक्षेत्रेषु भारत, क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम तदेव यथार्थज्ञानम् इति मम अभिप्रायः, मम अभिमतं, मम
ज्ञानं तदेव अस्ति इति भगवान् अत्र बोधयति। वयम् अत्र समापयामः। अद्य सर्वे न अवगतवन्तः इति मन्ये वर्गः अस्ति इति अग्रिमसप्ताहस्य वर्गे अहं सूचयामि। भवन्तः अपि परस्परं सूचयन्तु। वर्गः नास्ति चेत् अहं निश्चयेन मेसेज् स्थापयामि। वर्गः अस्ति इति प्रतिसप्ताहे आशुतोषजी स्थापयति, तदापि तद्विनापि सर्वे आगच्छन्तु इति अपेक्षा। कारणम् अद्य अर्धभागं जनाः एव अस्ति अत्र। भवतु, अद्य वयं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामय, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्ति। अवगमनमस्ति वा? एतद् शाङ्करभाष्यस्य पठने किञ्चित् काठिन्यम् अस्ति, तदापि किञ्चित् किञ्चित् अवगमनं भवति चेत् सन्तोषः। वयं भाष्यसहितम् अग्रे गच्छामः, तदा एव तस्य अगाधतां प्रति वयं गन्तुं शक्नुमः। भवताम् अभिप्रायः कः इति मध्ये सूचयति चेत् लाभः। नमस्ते। नमस्कारः। नमस्कारः। अत्र शाङ्करभाष्यं तु पदशः यदा वदति तदा तस्य अर्थमात्रम् अवगम्यते। तत्त्वं तु किञ्चित् विशदतया इतोपि अग्रिमवर्गे सूच्यते चेत् किञ्चित् क्षेत्रज्ञ विषये किञ्चित् विवरणम् अस्माकं कथं तादृश एक अवबोधः भवति इति। सामान्य ज्ञानम् अनन्तरम् एतादृश एक प्रज्ञानम् एवं कुर्मः। एकस्य श्लोकस्य सम्पूर्ण शाङ्करभाष्य अनन्तरं तत्र किम् उक्तमस्ति इति यद् मया अवगतं तदहं वदामि। भवताम् अवगमनं भवन्तः प्राप्नुवन्तु, तदापि प्रयत्नं करोमि। अवगतवान् अहं यद् उमा भगिनी उक्तवती तद् अवगतवान्। ममापि तत् फीलिङ्ग् अस्ति, यदा तत्र विद्यमानार्थकथनमेव इदानीं चलति खलु, तेन किम् अवगन्तव्यम् इति अस्ति, तद् अन्ते वयं चिन्तयामः। श्लोकस्य अन्ते इदानीं द्वितीयश्लोकस्य एव बहु शाङ्करभाष्यमस्ति, इतोपि अस्ति। कारणं क्षेत्र किम् अस्ति, क्षेत्रज्ञः कः अस्ति, एतद् विना एकः बोधः अस्ति। सः बोधः एव यथार्थबोधः, तज्ज्ञानमेव यथार्थज्ञानं। तद् किम् इति वदति, तदपि पश्यामः। तदेव मम जीवने तस्य सम्बन्धः कः, कथम् अहं तद् उपयुज्य परिवर्तनं प्राप्तुं शक्नोमि। सम्यक् भगिनि, तदपि वयं चिन्तयितुं शक्नुमः। भवन्तः अपि वक्तुं शक्नुवन्ति तो, एतादृशचिन्तनसमये भवतामपि चिन्तनं तत्सर्वं वयं वक्तुं शक्नुमः। अग्रिमश्लोकस्य पठने वयं तत् चिन्तयामः। पूर्णम् एतत् शाङ्करभाष्यम् अस्य अध्यायस्य क्षेत्रं पूर्णं शाङ्करभाष्ये कथं वदति इति साहित्यरीत्या पठित्वा तदनन्तरं चर्चा सेशन् कुर्मः चेत् वरं भवति। एतत् श्लोकद्वयमेव अभवत् किल। आमामां, तदेव पश्यामि। सम्यक् भगिनि, पूर्णतया वयम् एतस्य श्लोकम् अनन्तरम् अत्र यत् शाङ्करभाष्यमस्ति तत् पठामः, तदनन्तरं वयं चिन्तयामः तत् अस्माकं चिन्तने कथम् अवगमनं भवति इति चिन्तयामः। सम्यक्। अन्ये अपि वक्तुं शक्नुवन्ति यदा कदापि इच्छन्ति चेत्। संस्कृतेन वक्तुं कष्टमस्ति चेत् अन्यया भाषया अपि वदन्तु, चिन्ता नास्ति। नमस्ते महोदय। नमस्ते। धन्यवादः पद्मपाणि। धन्यवादाः। धन्यवादाः सर्वेषां। स्थगयामि। धन्यवादः महोदय। शुभदिनं। शुभं भूयात्।